वक्रतुंडाय सूर्यकोटि समप्रभ निर्विघ्नं गुरु मे देवा सर्वकार्येषु सर्वदा कार्यं मे सिद्धिर्मायातु तन्मे मयि द्वापरे विघ्नानि मायान्तु सर्वाणि विनायक। जय बोलो गजानन महाराज की जय। तदगत्वेन आवाहित देवताः षोडशोपचार पूजाख्यं कर्म करिष्येत्। तदध्यानं लक्ष्मीं क्षीरसमुद्रात्रयां श्रीरङ्गरामेश्वरीं दासीभूत समस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमो नमः। ध्यायामि ध्यानं समर्पयामि। ओम हिरण्यवर्णां हरणीं सुवर्णरत्नस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। तां मावह जातवेदो लक्ष्मीरमणपगामिनीं यस्यां हिरण्यं विद्येयज्ञामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्तिनारप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां तां सोऽस्मितां हिरण्यप्राकारामार्द्राञ्जलन्तीं तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तां योपह्वये श्रियं चन्द्रां प्रभासां विषसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये। वेदश्वदात्मा वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवरुक्षोरविल्वः तस्य वनानि तपसानुजन्तुमायान्तरायाश्च वाक्या लक्ष्मीः उभयतु मां देवसगकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्तु राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे। षड्विमासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतमसमृद्धिं च सर्वान्नरणतमेकाद गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां काम्योपक्वये श्रियं श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसः काममागोतिर्नाजः सत्यमशीमहि सोनां रूपवन्नस्यामहे श्रीयधां यशः कर्तमेन प्रजा भूत्वा मे सम्प्रभकर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रन्दस्निग्धानि जग्नेरवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। आर्द्रां यत्करणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। तां मावह जातवेदो लक्ष्मीरमणपगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽश्वान् विद्येयं पुरुषानहम् विश्वचिप्रेतो भूत्वा जुहुजादाद्यमन्वहम् श्रियः पञ्चदशश्चिच्च श्रीकामस्तततं जपेत् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ जातवेदसे सुनवाम सोममगादीयतो निदहाति वेदः सनः परिषदति दुर्गाणि विश्वानावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं गर्भफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथिवी बहुलान उर्वी भवातो गायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननाभादुरिजादिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं दोध्यविता तनूनां पृतनाजितकं सहमानमुग्रमग्निगुंभुवेम परमात् सतस्थात् सनः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताद्यग्निः
प्रदोषिकमीड्यो अध्वरेषु जनाच्च होतानं यस्य सत्से स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्युष्टमयुजो निषिक्तं तवेन्द्रविष्णोरणु सञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवील्लोक इदमादयन्ता आद्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् स्नानं समर्पयामि कुङ्कुमद्रव्याणि समर्पयामि हरिद्रव्याणि समर्पयामि समर्पयामि यों युवं वस्त्राणि वेमसावसा देवो रच्छिद्रावन्तवोह सर्गाः अवादिरतानदान विश्वरथेन मित्रावरुणा सचेते वस्त्रयुगं समर्पयामि श्रीचन्द्रं समर्पयामि कुङ्कुमद्रव्याणि समर्पयामि हरिद्रव्याणि समर्पयामि अहिरिवभोगैः पर्येति बाहुल्यायाहेतिं परिबाधमानः हस्तघ्नो विश्वावयुनानि विद्वान् पुमान् पुमागो संपरिपातु विश्वतः या गङ्गोदयासनी वालिया रागाया सरस्वती प्राणीमह्व ऊदये वरुणानि स्वस्तये पुष्पैः पूजयामि ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः गौरवमेण क्षत्रवेण कुङ्कुमार्चने श्रीमात्रै नमः मनसो